सम्भाषणसन्देशसंस्कृतमासपत्रिकायां प्रकाशितानां बालकथानां ध्वनिप्रसारणम् इदं बालमोदिनी इति। नाशस्य कारणं व्याक्षेपः। पूर्वं कश्चन बालकः वसति स्म। सः चतुरः परन्तु अलसः। कदाचित् सः वने भ्रमति स्म। तदवसरे कश्चन वृद्धः तम् उपसर्प्य अवदत्, भोः, भवतः मार्गे इतः अनतिदूरे एव एकस्मिन् कूपे बहूनि रत्नानि सन्ति। तानि तव उपयोगाय भवेयुः। अतः यदि इच्छा तर्हि तानि स्वीकर्तुम् अर्हति भवान् इति। बालकः तु रत्नानि इच्छति स्म एव, परन्तु कूपसमीपे गमने आलस्यम्। सः चिन्तितवान्, अहं रत्नानि इदानीं न स्वीकरोमि, पुनः कदाचित् स्वीकरिष्यामि इति। किञ्चित् कालानन्तरं सः वृद्धः पुनः आगतवान्। बालकम् आहूय सः अवदत्, भोः, भवतः मार्गे अन्यः कश्चन कूपः अस्ति। तस्मिन् शास्त्राणि सन्ति। तानि स्वीकृतानि चेत् भवतः महत् प्रयोजनं भवेत् इति। बालकः पुनः चिन्तितवान्, पूर्वनिर्दिष्टे कूपरत्नानि आसन्। एतस्मिन् कूपे पुस्तकानि सन्ति। एतानि भवन्ति भारयुतानि। एतानि स्वीकृत्य अहं कथं प्रवासं कुर्याम्? अतः एतानि अग्रे कदाचित् स्वीकरिष्यामि इति। किञ्चित् समयानन्तरं वृद्धः पुनः आगतवान्। सः उक्तवान्, पूर्वं यत् कूपद्वयं मया निर्दिष्टं तत्र रत्नानि पुस्तकानि च आसन्। अन्यस्मिन् कूपे जीवनार्थम् अपेक्षितानि औषधानि सन्ति। एतेषाम् उपयोगात् भवान् दीर्घायुः भवितुमर्हति इति। बालकः चिन्तितवान्, इदानीम् अहं नितरां श्रान्तः अस्मि। अन्यदा कदाचित् एतानि स्वीकरिष्यामि इति। दिनानि गतानि। अथ कदाचित् बालकेन धनस्य आवश्यकता अनुभूता। सः वृद्धस्य वाक्यम् अस्मरत्। शीघ्रं सः वनं गत्वा कूपस्य अन्वेषणं कृतवान्, परन्तु रत्नयुक्तं कूपं द्रष्टुं सः न शक्तवान् एव। ततः सः पुस्तकयुक्तं कूपम् अन्वेष्टुं प्रयासम् अकरोत्। सः अपि न प्राप्तः। तृतीयः औषधयुक्तः कूपः अपि तिरोहितः जातः आसीत्। ततः सः अवगतवान्, आलस्यकारणात् धनविद्या दीर्घायुष्यानि हस्तच्युतानि जातानि। आलस्यं यावत् स्यात् तावतेषा एव व्यथा। तत्तदिनस्य कार्याणि तत्तदिने एव करणीयानि। श्वः अग्रे वा करिष्यामि इति चिन्तनमेव अनर्थस्य कारणम् इति।